Hello, hi to everyone. I welcome you all to my channel Mantro. Today I am here with Aparajita Stotram, a powerful mantra dedicated to Goddess Durga. So let's start. ॐ नीलोत्पलदलश्यामां भुजङ्गाभरणान्वितां शुद्धस्फटिकसङ्काशां चन्द्रकोटिनिभाननां शङ्खचक्रधरां देवीं वैष्णवीमपराजितां बालेन्दुशेखरां देवीं वरदाभयदायिनीं नमस्कृत्य पपाठैनां मार्कण्डेयो महातपाः। मार्कण्डेय उवाच शृणुष्व मुनयः सर्वे सर्वकामार्थसिद्धिदाम् असिद्धसाधिनीं देवीं वैष्णवीमपराजितां विष्णोरियमनुप्रोक्ता सर्वकामफलप्रदा सर्वसौभाग्यजननी सर्वभीतिविनाशिनी सर्वैश्च पठितां सिद्धैर्विष्णोः परमवल्लभा नानया सदृशं किञ्चित् दुष्टानां नाशनं परं विद्यारहस्या कथिता वैष्णव्येषा पराजिता पठनीया प्रशस्ता वा साक्षात् सत्त्वगुणाश्रया। ॐ शुक्लाम्भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अथातः सम्प्रवक्ष्यामि ह्यभयामपराजितां या शक्तिर्मामकी वत्स रजोगुणमयी मता सर्वसत्त्वमयी साक्षात् सर्वमन्त्रमयी च या स्मृता पूजिता जप्ता नस्त्या कर्मणि योजिता सर्वकामदुघा वत्स शृणुष्वैतां ब्रवीमि ते यस्याः प्रणश्यते पुष्पं गर्भो वा पतते यदि म्रियते बालको यस्याः काकवन्ध्या च या भवेत् धारयेद्या इमां विद्यामेतैर्दोषैर्न लिप्यते गर्भिणी जीववत्सा स्यात् पुत्रिणी स्यान्न संशयः भूर्जपत्रे त्विमां विद्यां लिखित्वा गन्धचन्दनैः एतैर्दोषैर्न लिप्येत सुभगा पुत्रिणी भवेत् रणे राजकुले द्यूते नित्यं तस्य जयो भवेत् शस्त्रं वारयते ह्येषा समरे काण्डदारुणे गूल्मशूलाक्षिरोगाणां क्षिप्रं नाश्यति च व्यथां शिरोरोगज्वराणां न नाशिनी सर्वदेहिनाम् इत्येषा कथिता विद्या अभयाख्या पराजिता एतस्या स्मृतिमात्रेण भयं क्वापि न जायते नोपसर्गा न रोगाश्च न योधा नापि तस्कराः न राजानो न सर्पाश्च न द्वेष्टारो न शत्रवः यक्षराक्षसवेताला न शाकिन्यो न च ग्रहाः अग्नेर्भयन्न वाताश्च न समुद्रान्न वैविशात् कार्मणं वा शत्रुकृतं वशीकरणमेव च उच्चाटनं स्तम्भनं च विद्वेषणमथापि वा न किञ्चित् प्रभवेत्तत्र यत्रैषा वर्तते भया पठेद्वा यदि वा चित्रे पुस्तके वा मुखेऽथवा हृदि वा द्वारदेशे वा वर्तते ह्यभयः पुमान् हृदये विन्यसेदेतां ध्यायेद्देवीं चतुर्भुजां रक्तमाल्यां भरधरां पद्मरागसमप्रभां पाशाङ्कुशाभयवरैरलङ्कृतसुविग्रहां साधकेभ्यः प्रयच्छन्तीं मन्त्रवर्णामृतान्यपि नातः परतरं किञ्चिद्वशीकरणमनुत्तमम् रक्षणं पावनं चापि नात्र कार्या विचारणा प्रातः कुमारिकाः पूज्याः काय्यैराभरणैरपि तदिदं वाचनीयं स्यात् तत्प्रिया प्रीयते तु माम्। ॐ अथातः सम्प्रवक्ष्यामि विद्यामपि महाबलां सर्वदुष्टप्रशमनीं सर्वशत्रुक्षयङ्करीं दारिद्र्यदुःखशमनीं दौर्भाग्यव्याधिनाशिनीं भूतप्रेतपिशाचानां यक्षगन्धर्वराक्षसां डाकिनी शाकिनी स्कन्द कूष्माण्डानां च नाशिनीं महारौद्रीं महाशक्तिं सद्यः प्रत्ययकारिणीं गोपनीयं प्रयत्नेन सर्वस्वं पार्वतीपतेः तामहं ते प्रवक्ष्यामि सावधानमनाशृणु एकाह्निकं द्व्यह्निकं च चातुर्थिकार्धमासिकं द्वैमासिकं त्रैमासिकं तथा चातुर्मासिकं पञ्चमासिकं षाड्मासिकं वातिकपैत्तिकज्वरं श्लैष्पिकं सात्रिपातिकं तथैव सततज्वरं मौहूर्तिकं पत्तिकं शीतज्वरविषमज्वरं द्व्यह्निकं त्र्यह्निकं चैव ज्वरमेकाह्निकं तथा क्षिप्रं नाशयते नित्यं स्मरणादपराजिता यत एवागतं पापं तत्रैव प्रतिगच्छतु अमोघैषा महाविद्या वैष्णवी च पराजिता स्वयं विष्णुप्रणीता च सिद्धेयं पाठतः सदा एषा महाबला नाम कथिता ते पराजिता नानया सदृशी रक्षा त्रिषु लोकेषु विद्यते तमोगुणमयी साक्षद्रौद्री शक्तिरियं मता कुरुतान्तोऽपि यतो भीतः पादमूले व्यवस्थितः मूलाधारे न्यसेदेतां रात्रावेनै च संस्मरेत् नीलजीमुतसङ्काशां तडित्कपिलकेशिकाम् उद्यदादित्यसङ्काशां नेत्रत्रयविराजितां शक्तिं त्रिशूलंशङ्खै च पानपात्रं च बिभ्रतीं व्याघ्रचर्मपरिधानां किङ्किणीजालमण्डितां धावन्तीं गगनास्यान्तः पादुकाहितपादकां
दंष्ट्राकरालवदनां व्यालकुण्डलभूषितां व्यात्तवक्त्रां ललज्जिह्वां भ्रुकुटीकुटिलालकां स्वभक्तद्वेषिणां रक्तं पिबन्तीं पानपात्रतः सप्तधातून् शोषयन्तीं क्रूरदृष्ट्या विलोकनात् त्रिशूलेन च तज्जिह्वां कीलयन्तीं मुहुर्मुहुः पाशेन बद्धा तं साधमानवन्तीं तदन्तिके अर्धरात्रस्य समये देवीं ध्यायेन्महाबलां यस्य वदेन्नाम जपेन्मन्त्रं निशान्तके तस्य तथावस्थां कुरुते सापि योगिनी ॐ बले महाबले असिद्धसाधिनि स्वाहेति अमोघां पठति सिद्धां श्रीवैष्णवीं दुःस्वप्ने दुरारिष्टे च दुर्निमित्ते तथैव च व्यवहारे भवेत् सिद्धिः पठेद्विघ्नोपशान्तये यदत्र पाठे जगदम्बिके मया विसर्गबिन्द्वक्षरहीनमीडतं तदस्तु सम्पूर्णतमं प्रयान्तु मे सङ्कल्पसिद्धिस्तु तदैव जायतां तव तत्त्वं न जानामि कीदृश्यसि महेश्वरी यादृश्यसि महादेवी तादृश्यायै नमो नमः इति अपराजिता स्तोत्रं सम्पूर्णम्. If you have liked this video, please do subscribe and turn on the notification